अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। लोकसभायां एंटी पेपर लीक बिल अर्थात् परीक्षातः प्राक् प्रश्नपत्र प्रकटीकरणं विरुध्य विधेयके चर्चा पुनरपि प्रवर्तमाना स्यात्। गृहमन्त्री प्रस्तोष्यति जन्म मृत्यु पञ्जीकरणपरं संशोधन विधेयकम्। तत्रैव राज्यसभायां राष्ट्रगौरवापमान निवारण संशोधन विधेयकं चर्चायै अस्ति सूचीबद्धम्। प्रधानमन्त्री नरेन्द्र मोदी सचिवैः सह विहितवान् उच्चस्तरीयस्य समुपवेशनस्य अध्यक्षताम्। विकसित भारतस्य कार्यसूचिषु अभवत् विशिष्टा चर्चा। वर्षाणां प्रकोपेन ओडिशा राज्ये अनेक क्षेत्रेषु जलौघस्थितिः गभीरायते। छत्तीसगढ़ पूर्ववर्ती मध्यप्रदेश विदर्भेषु आगामिभ्यां दिवसद्वयाभ्याम् अत्यन्तं वर्षाभ्यः प्रवर्तिता अस्ति रक्तवर्णीया संचेतना। भारतेन एकदा पुनः संयुक्तराष्ट्र सुरक्षा परिषदि परिष्काराणां पक्षपोषणं विहितवान्। परिष्काराय चयनितदेशानां संकीर्णाः विभाजनकारिणः च हिताः सन्ति बृहत्यः बाधाः इत्युक्तं भारतेन। अपि च राष्ट्रमण्डलक्रीडासु हरजिन्दर गुलवीराभ्यां समर्जितं रजतपदकम्। पुरुषवर्गीये 10,000 मीटर परिमिते सिद्धः भारतीय पदक विजेता गुलवीरः। मुष्टामुष्टि क्रीडा प्रतियोगितायामपि नियतानि 3 पदकानि। साम्प्रतं वार्ताः विस्तरेण। लोकसभायां एंटी पेपर लीक बिल अर्थात् परीक्षातः प्राक् प्रश्नपत्र प्रकटीकरणं विरुध्य विधेयके चर्चा पुनरपि प्रवर्तमाना स्यात्। परीक्षाणां प्रश्नपत्र प्रकटीकरण प्रकरणस्य विरोधे कठोर प्रावधानयुतं विधेयकं लोकसभायां चर्चार्थम् अभ्युपगमनार्थं च सदने उपस्थापयन् केन्द्रीय मन्त्री जितेन्द्र सिंहः कथितवान् यत् एतद् विधेयकं छात्राणां कल्याणं प्रति प्रशासनस्य गम्भीरां प्रतिबद्धतां प्रकटयति। एतेन सममेव गृहमन्त्री अमित शाहः अद्य जन्म मृत्यु पञ्जीकरणपरं संशोधन विधेयकं लोकसभायां प्रस्तोष्यति। तत्रैव राज्यसभायां गतदिने ऐषमः सूक्ष्म लघु मध्यमोद्यम विकास संशोधन विधेयकं प्रस्तुतं गतम्। केन्द्रीय मन्त्री जीतन राम मांझी इत्यसौ विधेयकमिमं प्रस्तुतवान्। अस्य विधेयकस्य उद्देश्यम् ऐषमः सूक्ष्म लघु मध्यमोद्यम विकासाधिनियमे संशोधनमिति अस्ति। विधेयकस्य प्रस्तुतीकरणसमये विपक्षिदलानां सदस्यैः राजधान्यां दिल्ल्यां प्रदर्शनकारिणः छात्रान् विरुध्य प्रस्तुतम् अथ कथितम् आरक्षिकार्याचारं समाश्रित्य उद्घोषं समाचरितवन्तः। कोलाहलमध्ये तावत् उपसभापतिः हरिवंशः उच्चसदनस्य कार्याचरणम् आदिनं यावत् स्थगितवान्। सहैव राज्यसभायाः कार्यसूच्यां राष्ट्रगौरवापमान निवारण संशोधन विधेयकं चर्चायै सूचीबद्धमस्ति। उच्चसदने एतद् विधेयकं शुक्रवासरे उपस्थापितं गतम् आसीत्। तावत् उच्चसदने विपक्षस्य गतिरोधकारणेन साम्प्रतं यावत् विधेयकम् एतद् अभिलक्ष्य चर्चा नैव समारब्धा। प्रधानमन्त्री नरेन्द्र मोदी नवदिल्ल्यां प्रशासनस्य सचिवैः सह द्वितीयस्य उच्चस्तरीयस्य समुपवेशनस्य अध्यक्षतां विहितवान्। एतस्य सूचनां सामाजिके सञ्चारपटले एक्स इत्यत्र प्रकाशयन् प्रधानमन्त्री मोदी लिखितवान् यत् अद्य भारत प्रशासनस्य सचिवैः सह सम्पन्ने समुपवेशने अस्माभिः वित्तार्थव्यवस्था वाणिज्योद्योग प्रौद्योगिकी सदृश महत्वपूर्ण क्षेत्र सम्बद्धेषु विषयेषु चर्चा विहिता। नागरिक केन्द्रित सुशासनम् अतोपि प्रभावपूर्णम् आधारभूततन्त्रं च दृढयितुं स्वदेशस्य प्रौद्योगिकी विकासस्य च उपायेषु विशेषेण विमर्शः सम्पन्नः। एतस्मिन् क्रमे प्रमुखेषु क्षेत्रेषु युवोद्यमिकानां
प्रभागित्वस्य अपि आह्वानं विहितं गतम्। असम राज्ये जलौघस्थितिः प्रवर्तमाना अस्ति। अत्रान्तरे प्रधानमन्त्री नरेन्द्र मोदी असम राज्यस्य सांसदान् मिलितवान् अथ राज्यस्य विविधेषु भागेषु जलौघस्य वर्तमानस्थित्यां चर्चां कृतवान्। अस्याः वार्तायाः सूचनां प्रधानमन्त्री नरेन्द्र मोदी एक्स इत्याख्ये जनसञ्चारपटले प्रकाशितवान्। प्रधानमन्त्री कथितवान् यत् केन्द्रप्रशासनं प्रभावितानां जनानां साहाय्यार्थम् असम प्रशासनेन समं मिलित्वा कार्यं करोति। तावत् अहं समेषां सुरक्षार्थम् अथ कुशलक्षेमार्थं प्रार्थनां करोमि इति। संयुक्तराष्ट्र सुरक्षा परिषदि परिष्करणपरां याचनाम् अभिलक्ष्य भारतेन पुनः सविशेषं वक्तव्यं प्रकाशितम्। भारतेन स्पष्टं कथितं यत् सुरक्षा परिषद् प्रभावित्वेन समकालीनं च भवेत्। एतदर्थं परिष्काराणां स्थायि अस्थायि श्रेण्यां सदस्यतायाः च विस्तारः भवितव्यः। तावत् अत्र परिष्काराय चयनितदेशानां संकीर्णाः विभाजनकारिणः च हिताः सन्ति बृहत्यः बाधाः इति। रक्षाबंधन पर्वणः प्राक् दिल्ल्याः महिलाभ्यः प्रसन्नावही वार्ता सम्मुखम् आगता अस्ति। वस्तुतः दिल्ली प्रशासनेन लक्ष्मी योजनायै स्वीकृतिः प्रदत्ता अस्ति। एतद् योजनानुगुणं महिलाः आर्थिकरूपेण शक्ताः विधातुं ताभ्यः सनियमं ₹2,200 प्रतिमासं वित्तीयसहायता प्रदास्यते। प्रशासनस्य अनुसारं योजनायाः अन्तर्जालीयपटलम् ऑगस्ट मासस्य प्रथमदिनाङ्कतः पञ्जीकरणाय अनावृतं भविष्यति, यत्र पात्राणां महिलानां पञ्जीकरणं सम्पत्स्यते। रक्षाबन्धनपर्वणः च प्राक् क्रमेण प्रथमराशिं तदीयधनागारेषु प्रेषयितुं सन्नद्धता अस्ति। दिल्ली की बहनों से प्रॉमिस किया था, आज हमारी कैबिनेट की मीटिंग में उसे हमने पूरा किया है। दिल्ली लक्ष्मी योजना के नाम से हमारी ऐसी योजना जिसमें हम दिल्ली की बहनों को सशक्त बनाने के लिए आर्थिक रूप से ₹2,500 महीना देने वाले हैं, उसको हमने दिल्ली अपनी कैबिनेट मीटिंग में अप्रूव आज किया है और 1 अगस्त से इसका पोर्टल शुरू हो जाएगा। एलिजिबल बहनें उसमें अप्लाई कर पाएंगी। उत्तर प्रदेशस्य प्रयागराजे कावड़यात्रामाश्रित्य सन्नद्धताः तीव्रीभूताः सन्ति। जनपदाधिकारी मनीष कुमार वर्मा उक्तवान् यत् एतस्यै यात्रायै निर्धारितानां समस्तमार्गाणां निरीक्षणं सम्पन्नम् अथ अधिकतरसज्जताः अपि पूर्णतां गताः। तेन उक्तं यत् विद्युत् विभागाय, लोकनिर्माण विभागाय, नगर निगम पंचायत तवर्ति राज विभागाय अथ समस्तेभ्यः सम्बद्धेभ्यः विभागेभ्यः आवश्यकनिर्देशाः ख्यापिताः सन्ति। असौ उक्तवान् यत् घट्टेषु सुरक्षा व्यवस्था दृढा कृता अस्ति। समस्ताः अधिकारिणः सततं क्षेत्राणां निरीक्षणं प्रकृत्य व्यवस्थाम् अवलोकयन्ति, येन इयं कावड़यात्रा सुचारुतया सुरक्षिततया च सम्पद्येत। उत्तराखण्ड राज्यस्य रुद्रप्रयाग जनपदे अनारतं जायमानेन वृष्टिकारणेन अलकनन्दा मन्दाकिनी इति नदीद्वयम् आपच्चिह्नम् अतिक्रम्य प्रवहति। स्थितिं ध्यात्वा जनपद प्रशासनेन तत्र सञ्चेतना प्रकाशिता अस्ति। एतदनु प्रशासनेन सर्वे विभागाः सावधानाः भूत्वा स्थातुं निर्दिष्टाः सन्ति। नदीतटेषु निवसन्तः जनाः सुरक्षितस्थानेषु गन्तुं निवेदिताः सन्ति। अत्रान्तरे ऋतुविभागस्य सञ्चेतनां निध्याय सर्वे अधिकारिणः निज निज क्षेत्रेषु सजवं दृष्टिसन्धारणार्थं कथिताः सन्ति। तावत् प्रशासनेन कस्याः अपि सम्भावितस्थितेः सम्मुखीकरणाय साहाय्योद्धारदलानि सज्जार्थं निर्दिष्टानि सन्ति। आयकर विभागेन करदातारः निवेद्यन्ते यत् ते आयकर विवरणं समङ्कनाय जुलै मासस्य 31 दिनाङ्कस्य प्रतीक्षां नैव कुर्युः। विभागस्य अनुसारं 26-27तमाय आकलनवर्षाय अधुना यावत् 4 कोटितः अधिकम् आयकर विवरणस्य समङ्कनं सञ्जातमस्ति।
आयकर विभागेन विशेषतः उक्तं यत् येषां करदातॄणाम् ITR 1 ITR 2 इत्यनयोः आवेदनपत्रयोः किमपि एकमपि यदि प्रवर्तते तर्हि विवरणपूरणाय ई-फाइलिंग इत्येतस्य पटलस्य प्रयोगं विधाय स्वकं यथार्थं विवरणं पूर्णतः अविलम्बं च पूरयन्तु इति। पश्चिम एशिया क्षेत्रे प्रवर्धमाने संघर्षे अथ होर्मुज़ इति सामुद्रिकपोतमार्गे वाणिज्यिकपोतेषु सद्यः सञ्जातेषु आक्रमणेषु भारतेन गभीरा चिन्ता प्रकटिता। क्रीडावार्तायां राष्ट्रमण्डलक्रीडासु हरजिन्दर गुलवीर इत्येताभ्यां रजतपदकं समर्जितमस्ति। तत्रैव पुरुषवर्गीये 10,000 मीटर परिमिते भारतीयपदकविजेता गुलवीरः तत्र सिद्धः। मुष्टामुष्टि क्रीडा प्रतियोगितायामपि 3 पदकानि नियतानि सन्ति। एतेन सहैव एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।